श्री महेश्वरा पञ्चरत्ना स्तोत्रमि परमेश्वर वक्त्र पद्मम् परिशोषित पञ्चबाणम् भस्मत्रिपुण्डरचितं फणिकुण्डलाढ्यम् कुन्देन्दुचन्दन सुधार समन्दहासंजामि परमेश्वर खट्वाङ्गशूल हरिणानि पिनाकयुक्तान् गौरी कपोलकुचरञ्चित पत्र प्रातर्नमामि परमेश्वर पादपद्मम् पद्मोद्भवाम पद्माक्षनेत्र सरसीरुह पूजनीयम् पद्माङ्कुश सरोरु हलाञ्छनाढ्यम् प्रातः स्मरामि परमेश्वर पुण्यमूर्तिं कर्पूरकुन्द धलं गज चर्मचेलम् विभासमानम् विभूषित वामभागम् प्रातः स्मरामि परमेश्वर पुण्यनाम श्रेयः प्रदं सकल विनाशहेतुं। संसारतापशमनं कलितल्मशग्नम् गोकोटिदानफलदं स्मरणेन पुंसां श्रीपञ्चरत्न भक्त्या पठेद्यः प्रयतः प्रभाते आयुष्यम् आरोग्यम् अनेकभोगान् प्राप्नोति कैवल्यपदम् दुरापम् इति श्रीमच्छङ्कराचार्य कृतम् श्रीमहेश्वर पञ्चरत्नस्तोत्रम्